श्रीगणेशाय नमः अविनयमपनय विषय विषयमृगतृष्णां भूतदयां विस्तारय तारय संसारसागरतः दिव्यधुनीमकरन्दे परिमलपरिभोगसच्चिदानन्दे श्रीपतिपदारविन्दे भवभयखेदच्छिदे वन्दे सत्यपि भेदापगमेनाथ तवाहन्नमामकीनस्त्वम् सामुद्रोहितरङ्गः क्वचन समुद्रो नतारङ्गः उद्धृतनगनगभिदनुजदनुजकुलामित्रमित्रशिदृष्टे दृष्टे भवति प्रभवति न भवति किं भवति रस्कारः मत्स्यादिभिरवतारैरवतारवतावता सदा वसुधां परमेश्वरपरिपाल्यो भवता भवतापभीतोऽहं दामोदरगुणमन्दिरसुन्दरवदनारविन्द गोविन्दो भवजलधिमथनमन्दर परमं मे नारायण करुणामय शरणङ्करवाणितावकौ चरणौ इति षट्पदी मदीये सरोजे सदा वसतु इति श्रीमच्छङ्कराचार्यविरचितं षट्पदी स्तोत्रं सम्पूर्णम्